हरिः ओम् श्रीमन्नारायणीयमु भगवद्विभूतिभक्तियोगमुत् परमुरात्रेषु राज्ञां मनुरसि मुनिषु त्वं, त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयो नागानामस्यनन्तः सुरसरिदपि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थो भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेः विकसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन् त्वं तर्विरागे विकसति सनकैः सन्त्यजन्तो लभन्ते ते सत्ता स्फूर्ति प्रियत्वात्मकमखिलपदार्थेषु भिन्नेष्व निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं ज्ञानं कर्मापि भक्तिः त्रितयमिह भवत्प्रापकं प्रापकं तत्र तावत् निर्विण्णानामशेषे विषय इह भवेत् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगस्त्वयि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्तास्त्वयि च धृतरसा भक्तियोगो ह्यमीषां ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशान्मर्त्यलोके लभन्ते तत्रैव जन्म स्पृहयति भगवन्नाकगो नारको वा आविष्टं मां तु दैवात् भवजलनिधि पोतायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवातायितस्तारयेथाः अव्यक्तं मार्गयन्तः श्रुतिभिरपि न यैः केवलज्ञानलुब्धाः क्लिश्यन्तेऽतीव सिद्धिं बहुतरजनुषामन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफलेनवयं भक्तियोगः मूला देवहृदयस्त्वरितमयि भवत्प्रापको वर्धतां मे यत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिः कराग्रे पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादाशु शक्यं तदपि वसयितुं त्वत्कृपाचारुताभ्यां निर्विण्णः कर्म मार्गे खलु विषमतमे त्वत्कथादौ च गाढं कामानयि भुवनपते नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्या भजं स्तान् पुष्णेयां भक्तिमेव त्वयि हृदयगते मङ्क्षु नङ्क्ष्यन्ति सङ्गाः कश्चित् क्लेशार्जितार्ध क्षयविमलमतिर्नुद्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः वा चेतो मे दुःखहेतुः तदिह गुणगणं भावयत् सर्वकारी इत्युक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम् ऐलः प्रागुर्वसीं प्रत्यतिविवसमनाः सेवमानश्चिरं तां गाढं निर्विद्य भूयो सुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णः భగవద్భూతి భక్తియోగమోను తొంభది ఆరో దశకు సమాప్తము ఏకాదశ స్కంధ పరిచ్ఛేదం సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద लक्ष्मीनारायण नारायण गोविन्द द्वादशस्कन्धपरिच्छेदमु तोम्बदि एडव दशकमु उत्तमभक्तिप्रार्थना मार्कण्डेयोपाख्यानमु त्रैगुण्याद्भिन्नरूपं भवति हि ही भुवने हीनमध्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारभेदाः यदिह पुनस्तत्परं तत्तु सर्वं प्राहुर्नैर्गुण्यनिष्ठं तदनुभजनतो मङ्क्षुसिद्धो भवेयम् त्वय्येव सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्तैः सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान् दस्यौ विप्रे मृगादिष्वपि च सममतिर्मुच्यमानावमानस्पर्धासूयादिदोषः सततमखिलभूतेषु सम्पूजये त्वां त्वद्भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिं कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्मयोहं चरेयं त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश विभो भक्तिमार्गं मनोज्ञं तं चैनं भक्तियोगं द्रढयितुमयि मे साध्यमारोग्यमायुः दिष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजा एव दुग्धं मार्कण्डे हि पूर्वं गणकनिगदित ब्दायुरुच्चैः सेवित्वा वत्सरं त्वां तव भट निवहैर्द्रावयामासमृत्युम् मार्कण्डेयश्चिरायुः स खलु पुनरपि त्वत्परः पुष्पभद्रातीरे निन्ये तपस्यन् नतुलसुखरतिः षट्टु देवेन्द्रः सुरयुवतिमरुन्मन्मथैर्मोहयिष्यन् योगोष्मप्लुष्यमाणैर्नतु पुनरस त्वज्जनं निर्जयेत्कः प्रीत्या नारायणाख्यः त्वमथनरसख प्राप्तवानस्य पार्श्वं तुष्ट्यातोयमानः स तु विविधवरैर्लोभितो नानुमेने द्रष्टुं मायां त्वदीयां किल पुनरवृणोद्भक्तितृप्तान्तरात्मा माया दुःखा न मृगयते नो न माश्चर्यहेतोः या ते त्वय्या सुवाताकुलदगलत्तोयपूर्णातिघूर्णत् सप्तार्णोरासिमग्ने जगति स तु जले सम्भ्रमन् वर्षकोटीः दीनः प्रैक्षिष्टदूरे वटदलशयनं कञ्चिदाश्चर्यबालं त्वामेव श्यामलाङ्गं वदनसरसि जन्यस्तपादाङ्गुलीकं दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगतः स्प्रष्टु मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलं दृष्टवान् विष्टपौघं भूयोऽपि श्वासवातैः बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः दाश्लेष्टुकामस्त्वयिपि हिततनौ स्वाश्रमे प्राग्वदासीत् गौर्या तदग्रे पुरभिदध गतस्त्वत्प्रिय सिद्धा नेवास्य दत्त्वा स्वयमयमजरामृत्युतादीन् गतोऽभूत् एवं त्वत्सेवयैव स्मररिपुरपि स प्रीयते येन तस्मात् मोटित्रय्यात्मकस्त्वं ननु सकलनीयन्तेति सुव्यक्तमासीत् त्र्यंसेऽस्मिन् सत्यलोके विधिहरिपुरभिन्मन्दिराण्योर्ध्वमूर्ध्वं तेभ्योऽप्युर्ध्वं तु माया विकृतिविरहितो भाति वैकुण्ठलोकः तत्र त्वं कारणाम्भस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगात् उत्तमभक्तिप्रार्थना मार्कण्डेयोपाख्यानमोनु तोम्बदि एडो दशकं समाप्तमो ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಎಮದ ಬ್ರಹ್ಮವಲನ ಜಗದುತ್ಪತ್ತೇತೀ ಯತ ಯೋಸ್ಮಾದುತ್ತೀರ್ಣ ರೂಪಃ खलु सकलमिदं भासितं यस्य भासा यो वाचां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्रा नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते जन्माथो कर्म नाम स्फुटमिह गुणदोषादिकं वानयस्मिन् लोकानामोतये यः स्वयमनुभजते तानि मायानुसारी बिभ्रच्छक्तिररूपोऽपि च बहुतररूपोऽद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते नोतिर्यं च न मत्यं न च सुरमसुरं न स्त्रियं नोपुमांसं न द्रव्यं गुणमपि सदसद्वापि ते रूपमाहुः शिष्टं यत्स्यान्निषेधे सति निगमसतैर्लक्षणावृत्तितस्तत् वेद्यमानं परमसुखमयं भाति तस्मै नमस्ते मायायां बिम्बितस्त्वं सृजसि महदहङ्कार तन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैरपि सकल स्वप्नसङ्कल्पकल्पं भूयः संहृत्य सर्वं कमठ इव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते शब्दब्रह्मेति कर्मेत्यणुरिति भगवन् कालयित्यालपन्ति त्वामेकं विश्वहेतुम् सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिधं तत्तु तत्त्वं प्रेक्षामात्रेण मूल प्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा धत्ते या सा भविद्या गुणफणिमतिवद्वि स्वदृश्यावभासं विद्यात्वं सैव याता श्रुतिवचनलवैद्यत्कृपास्यन्दलाभे संसारण्यसद्यस्त्रुटनपरसुतामेति तस्मै नमस्ते भूषासु स्वर्णवद्वा जगति घटसरावादिके मृत्तिकावत्तत्वे सञ्चिन्त्यमाने स्फुरति तदधुनाप्यद्वितीयं वपुस्ते स्वप्नद्रष्टुः प्रबोधे तिमिरलयविधौ जीर्णरज्जोश्च यद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीताः पद्मजाद्याः पुनरुचितबलीनाहरन्तेकालम् येनैवारोपिताः प्राङ्जपदमपि ते च्यावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामं त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं त्रिसानामैक्यरूपम् त्रिभिरपि निगमैर्गीयमानस्वरूपं तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरह मनिसं त्वां सत्यं शुद्धं विबुद्धं जयति तव वपुर्नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगण व्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधिमहिमोल्लासि निर्लीनमन्तः निस्सङ्गानां मुनीनां निरुपमपरमानन्दसान्द्रप्रकाशं दुर्वारं द्वादशारं त्रिशतपरिमिळत् षष्टिपर्वाभिवीतं सम्भ्राम्यत् क्रूरवेगम् क्षणमनुजगदाच्छिद्य <Sus> सन्धावमानं चक्रं ते कालरूपं यथयतु न तु मां त्वत्पदैकावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात् जगदुत्पत्यादिवर्णनमु अनु तोम्बद् एदौ दशमु समाप्तमु नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण गोविंद लक्ष्मी नारायण नारायण गोविन्दशकमु भगवन्महिमा विष्णोर्वीर्याणि को कोवा कथयतु धरणे कश्च रेणोन्मिमीते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितं मोदते पूर्णसम्पत् योऽसौ विश्वानि धत्ते प्रियमिह परमं धाम तस्याभियां त्वद्भक्ता यत्र दस्य यत्र प्रवाहः आद्याया शेषकर्त्रे प्रतिनिमिषनवीनाय भर्त्रे विभूतेः भक्तात्मा विष्णवेयः प्रतिसति हविरादिनि यज्ञार्चनादौ कृष्णाद्यं जन्म वा महदिह महतो वर्णयेत् सोऽयमेव प्रीतः पूर्णो यशोभिः त्वरितमभिसरेत् प्राप्यमन्ते पदं ते हे स्तोतारः कवीन्द्रास्तमिह खलु यथा चेतयद्वे तथैव व्यक्तं वेदस्य सारं प्रणुवत जननोपात्तलीलाकथाभिः जानन्तश्चास्य नामान्यखिलसुखकराणीति संकीर्तयध्वं हे विष्णोकीर्तनाद्यैस्तव खलु महतस्तत्त्वबोधं भजेयं विष्णोः कर्माणि सम्पश्यत मनसि सदा यैः स यानीन्द्रस्यैष भृत्यः प्रियसख इव च व्यातनोत् क्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिसं यस्य सम्यक् प्रकाशं जागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते नो जातो जायमानोऽपि च समधिगतस्त्वन्महिम्नोऽवसानं देवश्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णो तं त्वां नानाविध मिनाविधनुतिवचनैरस्य लोकत्रयस्याप्योर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके आपः सृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे दधुस्त्वां यत्र त्वय्येव जीवा जलसयनहरे सङ्गता ऐक्यमापन् तस्याजस्य प्रभोते विनिहितमभवत् पद्ममेकं हि नाभौ दिक्पत्रं यत्किलाहुः कनकधरणिभृत्कर्णिकं लोकरूपं हे लोका विष्णुरेतत् भुवनमजनयत्तन्न जानीथ यूयं युष्माकं शन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपम् नीहारप्रख्यमाया परिवृतमनसो मोहिता नामरूपैः प्राणप्रीत्येकतृप्ताश्च रथ मखपराहं तनेच्छा मुकुन्दे मूर्ध्नामक्ष्णां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वं तत्प्रोत्क्रम्यापि तिष्ठन् परिमितविवरे भासि चित्तान्तरेऽपि भूतं भव्यं च सर्वं परपुरुषभवान् किं च देहेन्द्रियादिष्वाविष्टो ह्युद्गतत्वादमृत सुखरसं चानुभुङ्क्षे त्वमेव यत्तु त्रैलोक्यरूपं दधदपि च ततो निर्गतानन्तशुद्धज्ञानात्मावर्तसे त्वं तव खलु महिमा सोऽपि तावान् किमन्यत् स्तोकस्ते भागये वाखिलभुवनतया दृश्यते त्र्यं सकल्पं भूयिष्ठं सान्द्रमोदात्मकमुपरि ततो भाति तस्मै नमस्ते अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्त्वं व्यक्तं चाप्येतदेव स्फुटममृतरसाम्भोधिकल्लोलतुल्यं सर्वोत्कृष्टामभीष्टां तदिह गुणरसेनैव चित्तं हरन्तीं मूर्तिं ते पवनपुरपते पाहि मां कृष्णरोगात् महिमानु तोम्बति तम्बिदौ दशकं समाप्तमु नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण ना गोविन्द लक्ष्मी नारायण ना गोविन्द नूरव दशकमु केशादिपादान्तरूपवर्णनमु अग्रे पश्यामि तेजोनिबिडतरकलायावलि लोभनीयं पेयूषाप्लावितोऽहं तदनु तदुदरे ता दिव्यकैसोरवेशं तारुण्यारम्भरम्यम् परमसुखरसास्वाद रोमाञ्चिताङ्गैः आवीतं नारदाद्यैर्विलसदुपनिषत् सुन्दरी मण्डलैश्च नीलाभं कुञ्चिताग्रं घनममलतरं संयतं चारुभङ्ग्या रत्नोत्तं साभिरामं वलयितमुदयच्चन्द्रकैः पिञ्चजालैः मन्दारस्रन्निवीतम् तव पृथुकबरी भारमालोकयेघं स्निग्धस्वेतोर्ध्वपुण्ड्रामपि च सुललितां फालबालेन्दुवीथीं हृद्यं पूर्णानुकम्पार्णव मृदुलहरि चञ्चलद्भ्रूविलासैः आनीलस्निग्धपक्ष्मावळि परिलसितं नेत्रयुग्मं विभोते सान्द्रच्छायं विशालारुण कमलदलाकार मामुग्धतारं सिसिरितभुवनं। क्षिप्यतां मय्यनाथे उत्तुङ्गोल्लासिनासं हरिमणिमुकुर प्रोल्लसद्गण्डपाली व्यालोलत्कर्णपाशांचित मकरमणिकुण्डलद्वन्द्वदीप्रम् उन्मीलदन्तपङ्क्तिस्फुरदरुणतरच्छाय बिम्बाधरान्तः प्रीतिप्रस्यन्दि मन्दस्मितमधुरतरं वक्त्रमुद्भासतां मे बाहु द्वन्द्वेन रत्नोज्ज्वल वलयभृता कृत्वा वक्त्रविन्दे सुमधुरविकसद्रागमुद्भाव्यमानैः शब्दब्रह्मामृतैस्त्वम् शिशिरितभुवनैः सिञ्च मे ततिभिररुणितं कोमलं कण्ठदेशं वक्षः तरलतरसमुद्दिप्रहारण प्रसूनावळि किसलयिनीं वन्यमालां विना मुरसि मुरसितव तथा भावये रत्नमालाम् अङ्गे पञ्चाङ्गरागैः अतिशयविकसत् विकसत् सौरभाकृष्टलोकं लीनानेक त्रिलोकी विततिमपि कृशां बिभ्रतं मध्यवल्लीं शक्रास्मन्यस्ततप्तोज्ज्वलकनकनिभं पीतचेलं दधानं ध्यायामो दीप्तरश्मि स्फुटमणिरसनाकिङ्किणी मण्डितं त्वाम् ऊरु चारु तवोरु घनमसृणरुचौ चित्तचोरौ रमाया विश्वक्षोभं विशङ्क्य ध्रुवमनिसमुभौ पीतचेलावृताङ्गौ आनम्राणां पुरस्तान्यसनधृत समस्तार्धपाळी समुद्गच्छायं जानुद्वयं च क्रमपृथुलमनोज्ञे च जङ्घे निषेवे मञ्जीरं मुञ्जनादैरिव पदभजनं श्रेय इत्यालपन्तं पादाग्रं भ्रान्तिमज्जत् प्रणतजनमनोमन्दरोद्धार कूर्मम् उत्तुङ्गाताम्रराजन्नखरहिमकर ज्योत्स्नया चाश्रितानां सन्तापध्वान्त ततिमनुकलये मङ्गला मङ्गुलीनां योगीन्द्राणां त्वदङ्गेष्वधिकसुमधुरं मुक्तिभाजां निवासो भक्तानां कामवर्ष द्युतरुकिसलयं नाथते पादमूलम् नित्यं चित्तस्थितं मे पवनपुरपते कृष्णकारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशतु परमानन्दसन्दोहलक्ष्मीम् अज्ञात्वा ते महत्त्वं यदिह निगदितं विश्वनाथक्षमेथाः स्तोत्रं चैतत्सहस्रोत्तरमधिकतरम् त्वत्प्रसादाय भूयात् द्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारैरिदमिह कुरुतामायुरारोग्यसौख्यम् अज्ञात्वा ते महत्त्वं यदिह निगदितं विश्वनाथक्षमेथाः स्तोत्रं चैतत्सहस्रोत्तरमधिकतरम् त्वत्प्रसादाय भूयात् द्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यथा वर्णनेन स्फीतं लीलावतारैरिदमिह कुरुता मायुरारोग्यसौख्यम् अज्ञात्वा ते महत्त्वं यदिह निगदितं विश्वनाथ क्षमेथाः स्तोत्रं चैतत्सहस्रोत्तरमधिकतरं त्वत्प्रसादाय भूयात् ारायणीयं श्रुतिषु चतुत्यं लीलावतारैरेह कुरुतामायुरारोग्यसौख्यं भगवन्तुनि दिव्यमङ्गलस्वरूपवर्णनमु अनु नूरव दशकं समाप्तमुद्वादशस्कन्धपरिच्छेदं समाप्तमु श्रीमन्नारायणीयं समाप्तमु नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಓಂ